प्रधानमंत्री नरेंद्र मोदी अद्य मन की बात रेडियो कार्यक्रम माध्यमेन स्वविचारान् प्रस्तुयात्। मन की बात कार्यक्रमस्य सप्ताधिकैकशततमस्य संस्करणस्य प्रसारणं दूरदर्शनस्य आकाशवाण्याः च सर्वासु वाहिनीषु भवेत् प्रसारणम्। संविधान दिवसावसरे राष्ट्रपति पदासीना द्रौपदी मुर्मु अद्य उच्चतम न्यायालये डॉक्टर भीमराव अम्बेडकरस्य प्रतिमायाः कुर्यात् अनावरणम्। उपराष्ट्रपतिः जगदीप धनखडः अद्य सायं विधिमन्त्रालयस्य कार्यक्रमे कुर्यात् भागग्रहणम्। तेलंगाना राज्ये निर्वाचन प्रचारः तीव्रीभूतः। प्रधानमंत्री नरेंद्र मोदी अद्य तूप्रा निर्मल क्षेत्रयोः कुर्यात् जनसभे। गृहमन्त्रिणः अमित शाहस्य चतस्रः जनसभाः, कांग्रेस बीआरएस दलयोः अपि नैकाः जनसभाः। हमासेन संघर्ष विरामस्य द्वितीय दिवसे इस्राएल देशस्य 13 नागरिकाः, 4 वैदेशिकाः च बद्धजनाः निर्मुक्ताः। संघर्ष विरामानन्तरं गाजा क्षेत्रे शीघ्रतया प्राप्यन्ते साहाय्य सामग्र्यः। भारत ऑस्ट्रेलिया दलयोः मध्ये द्वितीया T20 क्रिकेट स्पर्धा अद्य तिरुवनन्तपुरम् इत्यत्र। पञ्चस्पर्धानां श्रृङ्खलायां भारतं 1-0 विरुध्य इत्यन्तरालेन अग्रत्वं भजते। चाइना मास्टर्स बैडमिंटन प्रतियोगितायाम् अद्य भारतस्य सात्विक साईराज चिराग शेट्टी इत्यनयोः युगलं क्रीडयेत् अन्तिमचक्रे। चीनस्य लियांग वेई केंग वांग चांग इत्यनयोः युगल विरुद्धं भवेत् स्पर्धा। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् जीडी न्यूज़ वार्ताप्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः 11 वादने मन की बात इति कार्यक्रमे देशविदेशस्य जनैः सह स्वविचारान् प्रस्तोष्यति। एतस्य कार्यक्रमस्य एतत् सप्ताधिकैकशततमं संस्करणमस्ति। एषः कार्यक्रमः आकाशवाण्याः दूरदर्शनस्य च सर्वासु वाहिनीषु प्रसारितः भवेत्। अपि च प्रसारणमेतत् आकाशवाणी समाचार अन्तर्जालपटले न्यूज़ ऑन AIR इत्यस्य दूरभाषा अनुप्रयोगे नरेंद्र मोदी इत्याख्ये दूरभाषानुप्रयोगे च उपलब्धं भवेत्। अस्य कार्यक्रमस्य साक्षात् प्रसारणम् आकाशवाणी समाचार, दूरदर्शन समाचार, प्रधानमंत्री कार्यालय, सूचना प्रसारण मन्त्रालयादीनां यूट्यूब वाहिनीषु अपि यथापूर्वं भवेदेव। अद्य देशे सर्वत्र संविधान दिवसः आचर्यते। संविधान दिवसस्य अवसरे राष्ट्रपति पदासीना द्रौपदी मुर्मु अद्य उच्चतम न्यायालये संविधान निर्मात्रे डॉक्टर भीमराव अम्बेडकरस्य प्रतिमायाः अनावरणं कुर्यात्। मुख्य न्यायाधीशः DY चन्द्रचूडस्य नेतृत्वे न्यायविदः डॉक्टर अम्बेडकरस्य प्रतिमायाः अनावरणं भविष्यति। ध्येयास्पदमिदं यत् ऊनपञ्चाशदधिकनवदशशततमाब्दस्य नवम्बर मासस्य 26 दिनाङ्कः स्वतंत्र भारतस्य इतिहासे एकः ऐतिहासिकः दिवसः आसीत्। अस्मिन् दिने संविधानं निर्मितम् अभवत्, ततः पश्चात् एतत् अङ्गीकृतम् अपि जातम्। अस्य दिवसस्य स्मृतौ प्रतिवर्षं नवम्बर मासस्य 26 दिनाङ्के संविधान दिवसः आचर्यते। उपराष्ट्रपतिः जगदीप धनखडः अद्य संविधान दिवसावसरे विधिमन्त्रालयद्वारा आयोजिते कार्यक्रमे मुख्यातिथिरूपेण सम्मिलितः भवेत्। विधिमन्त्रालयः अथ भारतीय विधि संस्थानं सम्मिल्य नवदिल्ल्याः विज्ञानभवने राष्ट्रीयस्तरीयायाः परिवर्तनकारिण्याः संगोष्ठ्याः आयोजनं कुरुतः। अत्र 5 प्रविधिसत्राणि आयोजितानि भवेयुः, यत्र विधिविशेषज्ञाः, नीतिनिर्मातारः, शिक्षाविदः अथ अन्ये गणमान्याः देशस्य विधिव्यवस्थायां परिष्काराः आनेतव्याः इत्येतस्मिन् विषये विमर्शं कुर्युः। अत्रावसरे A Guide to Alternative Dispute Resolution अथ च Perspectives on Constitution and Development इत्येतयोः पुस्तकयोः विमोचनमपि भवेत्।
राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य द्विदिवसीय यात्रायै ओडिशा राज्यं गच्छेत्। राष्ट्रपतिः श्वः पारादीपे पारादीप जलपोताश्रय प्राधिकरणेन आयोजिते बोयिता वन्दना समारोहे भागं गृह्णीयात्। आभासीय माध्यमेन मल्टी मॉडल लॉजिस्टिक पार्क इति उद्यानस्य उद्घाटनमपि असौ तत्र कुर्यात्। सा नूतन जलाशयस्य जलशोधन संयन्त्रस्य जलपोत यातायात प्रबन्धनस्य सूचना प्रणाल्याः च आधारशिलामपि स्थापयेत्। तत्र ओडिशा यात्राक्रमे राष्ट्रपतिः धीवरैः सह संवादनमपि कुर्यात्। तेलंगाना राज्ये निर्वाचन प्रचारः अन्तिमचरणे अस्ति। राज्ये प्रचारार्थं केवलं 4 दिवसाः अवशिष्टाः सन्ति। अस्मिन् मासे 30 दिनाङ्के राज्ये मतदानं भविष्यति। सर्वेषां प्रमुखदलानां शीर्षनेतारः विभिन्नेषु निर्वाचनक्षेत्रेषु प्रचारं तीव्रतया आचरन्ति। भारतीय जनता पार्टी इति दलं, कांग्रेस दलं, प्रमुखदलानां च शीर्षनेतारः प्रचारं कुर्वन्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य तेलंगाना राज्ये तूप्रान् इत्यत्र निर्मले च जनसभाः कुर्यात्। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी ह्यः तेलंगाना राज्यस्य कामारेड्डी इत्यत्र जनसभां सम्बोधितवान्। तेन उक्तं यत् भाजपादलं यद्वदति तद् निश्चयेन पूर्णं करोति। तेन तेलंगाना राज्यस्य जनता आश्वस्ता यत् राज्ये भाजपादलस्य प्रशासनसङ्घटने पश्चवर्ती समाजात् एव मुख्यमन्त्री चितः भवेत्। सः स्वीये सम्बोधने मडिगा समुदायस्य उत्थानाय प्रशासनस्य प्रयासान् चर्चितवान्। तेलंगाना की इस विकास यात्रा में मादिगा समुदाय के साथ जो अन्याय हुआ है उसे बीजेपी भली भांति समझती है। इस अन्याय का अंत करने के लिए भारत सरकार प्रतिबद्ध है। काम को तेज गति से आगे बढ़ाने के लिए एक कमेटी का गठन कर रही है। ये कमेटी आपको न्याय दिलाने की पहल करेगी और आपके सशक्तिकरण का एक नया रास्ता बनाएगी। माडिगा समुदाय से जुड़ी एक बड़ी न्यायिक प्रक्रिया सुप्रीम कोर्ट में भी चल रही है। ये केस मजबूत हो सके इसके लिए हम हर संभव प्रयास कर रहे हैं। प्रधानमंत्री नरेन्द्र मोदी ह्यः बेंगलुरु स्थिते हिंदुस्तान एरोनॉटिक्स लिमिटेड इत्यत्र गतवान्। प्रधानमंत्री स्वदेशी योद्धि विमाने तेजस इत्यस्मिन् आरूढः अपि जातः। प्रधानमन्त्रिणा सामाजिकसञ्चारपटले एक्स इत्यत्र लिखितवान् यत् अहम् अद्य तेजस्याने आरुह्य अत्यन्तं गर्वेण वक्तुं शक्नोमि यत् स्वकठोरपरिश्रमकारणात् वयम् आत्मनिर्भरतायाः क्षेत्रे कस्मादपि न्यूनाः न स्मः इति। भारतीयवायुसेनायै DRDO, HAL इत्येताभ्यां सहैव समस्तभारतवासिभ्यः च हार्दिक्यः मदीयाः शुभकामनाः। राजस्थाने 200 आसनेषु 29 आसनेषु ह्यः मतदानं सम्पूर्णतां गतं। ह्यः प्रातः 7 वादनादारभ्य सायं 6 वादनं यावत् तत्र राजस्थाने मतदानम् अनुष्ठितम् अभवत्, यत्र 62,800 प्रत्याशिनां निर्वाचनात् परं राजनीतिसम्बद्धं प्रतीक्षमाणं भाग्यं तत्र मतदानकेन्द्रीये यन्त्रे पिहितं जातम्। मतदातृषु तावत् वृद्धाः, प्रौढाः, महिलाः, युवानः अथ अनेके प्रसिद्धाः जनाः अपि विशेषतः तत्र दृष्टिं गताः। निर्वाचनायोगानुसारेण तत्र राजस्थाने प्रायः 70% मतदानम् अनुष्ठितम् अभवत्। अथ एतद् ज्ञातम् एव सर्वैः यत् डिसेम्बर् मासस्य 3 दिनाङ्के मतगणना आयोजिता भवेदिति।
भारतीयान्तरिक्षानुसन्धानसङ्घटनस्य अध्यक्षेण एस् सोमनाथेन गगनयानाभियानविषये विज्ञापयता उक्तं यत् अग्रिमवर्षस्य एप्रिल् मासं यावत् मानवरहितम् अन्तरिक्षाभियानम् अन्तरिक्षं यावत् गतं ततः धरातलं यावत् प्रत्यावर्तितं च भवेत् इति वयं दृढं विश्वसिमः। तेन उक्तं यत् अभियानार्थं क्षेपणीयगताः सर्वविधसन्नद्धताः प्रायः पूर्णीकृताः एव सन्ति। डिसेम्बर् मासान्तं यावत् एतदर्थं प्रायः विशेषसज्जता अपि सिद्धा स्यात्। The Gaganyaan program has now entered into a realization phase, finally into the full-fledged realization fast pace, and that is evidenced by the TV-D1 mission, which is the abort mission. Now in the coming days we are going to have the first unmanned GX mission. The rockets main parts are almost getting completed. I came to know that Mahendragiri has completed the L110 stage. The first stage motors are fully cast. Now we are only waiting for the crew module sub-assemblies to be completed. So if you look at everything, early next year or third, fourth month of next year, we can do the first unmanned mission to orbit and bring it back. So that's our target. गाजा क्षेत्रे चतुर्दिवसीय संघर्षविरामस्य द्वितीये दिने हमास इत्येतेन आतङ्किगुल्मेन 13 इस्रायेल् वास्तव्यान् नागरिकान् समेत्य 17 बन्धकाः विमोचिताः। संघर्षविरामस्य द्वितीये दिने बन्धकानाम् अथ बद्धकारागाराणां विमोचनविषये ऊहापोहस्थितिः यद्यपि दृष्टिं गता तथापि हमास इत्येतेन आतङ्किगुल्मेन रात्रिं यावत् आहत्य 17 बन्धकाः विमोचिताः। एते समये अपि बन्धकाः रेड् क्रॉस् इत्यस्मै समर्पिताः जाताः। ततः इस्रायेल् देशेन अपि संघर्षविरामस्य द्वितीये दिने 49 संख्याकाः पैलेस्टीन् जनाः विमोचिताः। भारत ऑस्ट्रेलिया दलयोः मध्ये द्वितीया T20 क्रिकेट् स्पर्धा अद्य तिरुवनन्तपुरम् इत्यत्र भविष्यति। पञ्चस्पर्धानां शृङ्खलायां भारतं 0-1 इत्यन्तरालेन अग्रत्वं भजते। सूर्यकुमार यादवस्य नेतृत्वे भारतीयं क्रिकेट् वृन्दं प्रथमस्पर्धावत् विजेतृत्वम् आप्तुं कृतप्रयत्नं भवेत्। भारतेन तावत् तिरुवनन्तपुरम् इत्यत्र स्पर्धात्रयं क्रीडितमस्ति यत्र स्पर्धाद्वये भारतेन जयः लब्धः इति अवधेयास्पदम्। अद्य चीन मास्टर्स् बैडमिण्टन् प्रतियोगितायाः अन्तिमचक्रस्य क्रीडां सात्विक् साईराज चिराग शेट्टी च इत्यनयोः भारतीययुगलं क्रीडेत्। अन्तिमचरणे भारतीययुगलस्य चीनदेशस्य लियांग वेंग किंग वांग चोंग इत्यनयोः युगलेन सह सामुख्यं भवेत्। प्रिय वीक्षकाः, वार्तावली कार्यक्रमस्य अभिनवाङ्कस्य पुनः प्रसारणं भवद्भिः सद्य एव नाम एतस्मात् वार्ताप्रसारणात् परमेव प्रातः 7:30 द्रष्टुं शक्येत। ओडिशा राज्यस्य पुरी नगरे भगवते सूर्याय अस्ति समर्पितं सुविख्यातं कोणार्क मन्दिरम्। 19th सेंचुरी में एरी और प्राट ने इसको इन्वेंट किया, लेकिन जब महाभारत देखते हैं तो आश्चर्यजनक रूप से हमें इस सिद्धांत की परिलक्षित वहाँ मिलता है। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवम्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।